पाण्डित्यं परमेश्वरी स्तुतिविधौ नैवासयन्ते किराम् वैरिञ्चाम्यविकुम्भनानि विकलद्गर्वाणि शर्वाणि ते स्तोतुं त्वां परिपुल्लनीलनलिनक्षामाक्षि कामाक्षि मां वासाली कुरुते तदाभिनितरां तत्पादसेवादरः ताभिञ्चस्तबकद्विषेदनुपृतां दारिद्र्यमुद्राविषे संसाराख्यतमो मुषे पुररिभोः वामाङ्गसीमाजुषे कम्पाधीरमुभेयुषे कवयतां जिह्वा कुडीं जग्मुषे विश्वत्राणभुषे नमोऽस्तु सततं तस्मै परज्योतिषे ये सन्त्यारुणयन्ति शङ्कटजडा गान्तार सन्तार्पकं सिन्दूरन्ति च ये पुरन्दरवतु सीमन्तरे पुण्यं ये परिभक्वयन्ति भजतां काञ्चीपुरे मामनी पायासु परमेश्वरप्रणयिनी पादोद्भवाः पांसवः कामाडम्बरपूरया शिशिरुचा कम्रस्मिदानां दिशा कामारेरनुरागसिन्धुमधिकं कल्लोलितं दन्वती कामाक्षीद् समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पतडे जृम्भते कामाक्षीन पराक्रमप्रकटनं सम्पादयन्ती तृषा श्यामाक्षीर सहोरश्मिदरुची प्राक्षालिता सान्तरां वामाक्षी जनमौलिभूषणमणिः वासां परा देवता कामाक्षी दिविबाधिकापि करुणा कम्पातडिन्यास्तडे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानने सीमा शून्यकविद्भवश्च जननी या काभिकादम्बिनी मारारादिमनोविमोहनभितौ काचित्तमः कन्दली कामाक्ष्या का करुणा कटाक्षलकरी कामाय मे कल्पतां प्रौढध्वान्तगदम्बके कुमुदिनी पुण्याकुरं दर्शयन् ज्योत्स्नासङ्गमने विकोकमिथुनं मिश्रं समुद्भावयन् कालिन्दीलगरीदशां प्रकटयन् कम्रां नभस्यत्पुतां कच्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः दन्त्राहीनदमालनीलशुषमैः दारुण्यलीलागृहैः दारानादकिशोरलाञ्छितकसैः ताम्रारविन्देक्षणैः मादः संश्रयतां मनो मनसि च प्राकल्प्यनाडिन्दमैः कम्पाधीरसरैस्गणैः गणस्तनपरैः पुण्याङ्कुरैः साङ्करैः नित्यं निश्चलतामुपेत्य मरुतां रक्षाविधिं पुष्णति तेजस्सञ्चयपाडवेन किरणान् उष्णद्युतेर्मुष्णति काशी मध्यकथाभिदीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहोस्मृताभिदमशां निर्वापिका दीपिकां कान्तैशेखरुषां सयैर्प्रमते
प्रमरितं मन्दस्मितै पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयोः नेत्रद्विषाभद्रिदं कम्पादीरवनान्तरं विदधती कल्याणजन्मस्थली काञ्ची मध्य महामणिर्विजयते काचित् कृपाकन्दली रागचन्द्रसमानकान्तिवदना नागादिराजस्तुता मूकानामभिगुर्वदी सुरतुनीकासवाक्यैर्भवम् श्रीकाञ्चीनगरी विकाररसिका शोकापहन्त्री शता एका पुण्यपरम्परा पशुपतेर् आकारिणी राजदेहे जादासीदलचैदलः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणदः सन्तापविच्छेदिनी आश्चर्यं बहुकेलनं वितनुते नैचल्यमाबिप्रति कम्पायास्तडसीं निकापितडिनी कारुण्यपादो मयि ऐक्यं येन विरच्यते हरतनौ तं भावभुम्भाविके रेखायस्कचसीं निशेखरदशां नैक्षाकरीकाहते औन्नत्यं पुकुरेदियेन स महान् मेनासहस्रानुमान् कम्पातीरविकारिणा सशरणाः तेनैव दाम्ना वयम् अक्ष्णोच्चस्तनयो श्रिया श्रवणयोः बाह्वो च मूलं स्पृशन् उद्धंसेन मुखेन स प्रतिदिनं गृह्यन् भयो जन्मने माधुर्येण किरां कदेन मृदुना हंसाङ्गनां के भयन् काञ्चीसीम्नि सकास्तिकोऽपि कविता सन्तानबीजाङ्कुरः कण्डं चान्द्रमसं वदं समनिशं काञ्चीपुरे केलनम् कालायच्च विदस्करीं तनुरुचिं कर्णे जबे लोचने दारुण्योष्मणगं वसस्तनपरं जङ्घास्पृशं कुन्दलं भाग्यं देशिगसञ्चितं मम कथा सम्पादयेदम्बिके तन्वाणं निजकेलिसौदसरणिं नैसर्गिहीनां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अम्को वञ्चन चुञ्चु किञ्चन भजे काञ्चीपुरीमण्डलम् पर्यायच्च विभागशासनमनेके बौष्पेशवं पौरुषम् आलोके मुखपङ्कजे सदतती सौदाकरीं साधुरीं सूडालङ्क्रियमाणपङ्कजवनी वैराग्यमप्रक्रिया मुक्तस्मेरमुखी गणस्तनतटी मूर्छालमध्याञ्चिता काञ्चीसीमणिमहामिनी विजयते काचिज्जगन्मोहिनी यस्मिन्नम्ब भवत्कटाक्षरजनी मन्देऽपि मन्दस्मिते ज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यको देहिनम् द्राक्षामाक्षिकमाधुरीमतपरव्रीडाकरी वैकरी कामाक्षी स्वयमादनोत्य
विसृतिं वामेक्षणे वक्षणं कालिन्दी जलकान्तयस्मितरुचि स्वर्वाहिनी पादसी प्रौढध्वान्तरुचस्फुटादरमहो लौहित्यसन्ध्योदये माणिक्यो बलकुण्डलां सुशिखिनी व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्ष सुषमागा कामहर्षिराजन्ति ते कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कसबरलचन्द्रा चन्द्रावतं सधर्मिणी कविकुलकिरश्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरकम्पा कम्पातडे परिशोभते सरसवससां वीसी नीसी भवन्मधुमाधुरी परितभुवना कीर्तिर्मूर्तिर्मनोभवजिह्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्ची भूषे कटाक्षतरङ्गितम् प्रमरिदसरित्कूलः नीलोत्पलप्रभया भया नदजनदमकण्ठी दुण्डीरसीम्नि विजृम्भते असलदवसा मेघः भागप्रसूनशरासन प्रतिपदमनोहारी नारीकुलैः शिखामणिः मधुरवशो मन्तस्मेरा मदङ्गजकामिनः तरुणिमनुशब्दाभिञ्चाभाः तमः परिपन्दिनः कुशपर्णदा गुर्युः भद्रं कुरङ्गविलोचनाः कलिदकरुणा काञ्ची वाजकबालिमहोत्सवाकां कमलसुषमा कक्ष्यारोके विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्दलबन्धुराः सुचिरऋषिभिस्ताभिञ्च श्रीप्रभञ्जन सुञ्जवः पुरविजयिनः कम्पाधीरे स्फुरन्ति मनोरथाः कलिधरदयः काञ्ची लीलाविधौ कविमण्डली वसनलहरी वासन्तीनां वसन्तविभूदयः कुचलितविदये भूयासुः मे कुरङ्गविलोचनाः कुसुमविशिखाराधेः आक्ष्णां कुतूहलविप्रमाः कपलिततमस्कण्ठाः दुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानानां मरुन्दुदचे शेखराः नयनसरणे नेति यां सत्कथानुभवन्ति मे तरुणजलदश्यामाः सम्भोस्तयः फलविप्रमाः असरममिषुं दीनं मीनध्वजस्य मुखश्रियां सरसिजभुवो यानं म्लानं कथेन च मञ्जुना धृदससदसा मन्नं खिन्नं किरासविदन्वती तिलकयदि सा कम्पा
धीरं त्रिलोचनसुन्दरी जननि भुवने शङ्क्रम् एकं कियन्दमनेकसं कुपुरुषकरपृष्ठैः दुष्टैतनैरुदरं बरिः तरुणकरुणे तन्त्रा शून्ये दरङ्गयलोचने नमदिमयि ते किञ्चित् काञ्चीपुरी मणिदीपिके मुनिजनमनः फेदीत्रत्रं स्फुरत्करुणा नटी विहरणकलाकेकं काञ्चीपुरी मणिभूषणं जगति महदो मोकौ व्याधेन्द्रणां परमौषधं पुरुह पुरुह पुरहरतृषां साफल्यं मे पुरः परिजृम्भतां गुणिजनमनोधाम्ने दाम्ने वसोमयजाह्नवी हिमगिरिदडप्राक् वारायाक्षराय परात्मने विकरणजुषे काञ्चीदेशे महेश्वरलोचन हृदयसरसक्रीडा सौदाङ्गनाय नमो नमः मरकतरुषां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाद्यभयोनिदेहे चुषरितबलं काञ्चीबाजो जनस्य पचेलिवम् किमसि करिणो वंशस्य एकं वदं समुपास्मके प्रणमनदिनारम्भे कम्बानदी सखिदावके सरसकविदोन्मेषः भूषा सदां समुदञ्चितः प्रतिपडमहाप्रौढ प्रोत्य कवित्वकुमुद्वदीं नयति दरसा निद्रा मुद्रां नटेश्वरकन्यके समिदजडिमारम्भा कम्पातडी निगडेशरी निगददुरितस्तोमा सोमार्तमुद्रितकुन्दला फलितसुमनो वाञ्छा वाञ्छायुधि परदेवता सबलयदुमे नेत्रे गोत्रेश्वर प्रियनन्दिनी ममदु पिशना भीत्या जाड्यादिरेककदं त्वया कुमुदसुषमा मैत्री भात्री वदंसि दकुन्दलां जगदिदमिदस्तम्भां कम्पानदी निलयामसौ शयदि कलत्रन्त्रा चन्द्रावदं सधर्मिणीं परिमलपरिबाहोत्रेकं वयोमुनिकाञ्चने शिखरिणि पुनद्वैदी भावं शशिन्यरुणादवम् अभिसजनयन् कम्पोः लक्ष्मीरनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे सखास्ति पराक्रमः पुरतमयुधुर्वामोस् सङ्गस्थले नरसज्ञया सरसकविता भाजां काञ्चीपुरोदरसीमया तडपरिसरैर्नीकारात्रेर्वसोभिरकृत्रिमैः किमिव नदुलां संस्मच्छेतो महेश्वरि काहते नयनयुगलीमस्माकीनां गतानुबले ग्रहीं विदधति कथौ व्याकुर्वाणा गजेन्द्रसमधिक्रियां
मरकदरुषो माघे चाना गनस्तननमृताः सुकृतविभवा प्राञ्चः काञ्चीवदं सदुरन्दराः मनसि जयच प्रारम्भर्यं मरन्दजरिसुवां कविकुलकिरां गन्धं कम्पनदि तडमण्डनं मधुरललितं मत्कं चक्षुर्मनीषि मनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलितदमोलीलां नीलारविन्दविलोचनां दहनविकसद्बालां श्रीकाम्पकोटिमुभास्मके करत्रुदसञ्चूलां कालारिसिद्धहरां परां मनचिजकृपालीलां लोलालकाम् असिकेक्षणां कलालीलासाला कविकुलवसकैरभवनी सरज्योत्स्नातारा शशधरसि सुश्लाघ्यमुकुडी पुनीतेन कम्पा पुलिनतडसौहार्दधरला कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषी नमस्तानं रेभ्यः स्तनकरिमवर्कर्वेण गुरुणां ददानेभ्यः शूडाभरणम् अमृतस्यन्ति शिशिरं सदा वास्तव्येभ्यः सविदपुविकम्बाक्यसरिदः यशो व्यापारेभ्यः सुहृदविभवेभ्यः प्रतिपदेके अशूयन्ति कासिन् मरकतरुजो नाकिमुकुडी कदम्बं चुम्बन्ति चरणनगचन्द्रांशुपडलैः दामो मुद्रां विद्रावयतु मम काञ्चिनिलयां हरो सङ्कः श्रीमन् मणिगृहमहादीपकलिकाम् अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्दाना कान्तिं निजरुचिविलासैर्जलमुषां स्मरारेस्तारल्यं मनसि जनयन्ति स्वयमहो कलत्कम्पा शम्भा परिलसति कम्बा परिसरे सुधाडिण्डीरश्रीः स्मितरुषिषु दुण्डीरविषयं परिष्कुर्वाणासौ परिकसितनीलोत्पलरुचिः स्तनाभ्याम् आनम्रा स्नपकयतु मे काङ्क्षिततरुं तृषामैशानीनां सुकृतफलपाण्डित्यकरिमा कृपादाराद्रोणी कृपणदिशनानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोत्तं सकलिकां पराकाञ्चीलीला परिसयवती पर्वतसुधां किराणि देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीगन्धः सुकृतपरिपाडी हिमगिरेः विधात्री विश्वेषां विषमचरवीरत्वचपटी सखी कम्पानत्याः पदहसितपादोजयुगली पुराणी पायान्नः पुरमदन साम्राज्य पदवी
दरिद्राणां मध्ये दरदलितदाभिञ्च सुषमाः स्तनाभोगक्लान्ताः दरुणगिरिनाङ्काङ्गितकसां हरादीना नाना विपुतमुकुडीसुम्बितपदाकां कदा कम्पादीते कदय विकरामो गिरिसुते वरीवर्तुस्ते मा त्वयि मम गिरां देवि मनसः नरी नर्तु प्रौढा वदनकमले वाक्यलहरी सरीसर्तु प्राज्ञां जननि जडिनः परजने सरीसर्तु प्राज्ञा जननि जडिमानः परजने शरीरस्तु स्वैरं जननि मयि कामाक्षि करुणाम् क्षणाते कामाक्षी भ्रमरशुषमाशी क्षणगुरुः कडाक्षौ व्याक्षेबः मम भवतु मोक्षाय विपदां नरीरतु स्वैरं वसनलहरी निर्जरपुरी सरिद्वीसीनीसी करणपडुरास्ये मम सताम् पुरस्तान्मे भूयः प्रशमनपर स्तान्मम रुजां प्रसारस्ते कम्पा तडविकृति सम्पादिनि तृशोः इमां व्याख्यामुरी गुरु जपदि दूरी कुरुदमः परिबाहं मत्कं सपदि बुधलोकं च नय माम्